नमो नमः। इदं मैत्री संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ्। प्रधानमंत्री नरेंद्र मोदी प्रधानमंत्री जोनास गर्ह स्टोरे च ओलो नगरे प्रतिबंधिता प्रतिनिधिस्तरीय वार्तालापं कृतवन्तौ। स्वच्छ ऊर्जायाः नीलार्थव्यवस्थायाः हरित संक्रमणस्य च क्षेत्रेषु सहकारं वर्धयितुं महत्वपूर्णं सोपानं लक्ष्यीकृत्य भारत नार्वे सम्बन्धं हरित सामरिक सहभागित्वं प्रति उन्नतीकर्तुम् उभावपि नेतारौ सहमतौ अभवताम्। वार्तालापस्य समये नेतारौ द्वैपाक्षिक सम्बन्धानां सम्पूर्ण क्षेत्रस्य समीक्षाम् अकुरुताम्। प्रधानमन्त्रिणा नरेंद्र मोदिना ह्यः स्वीडन देशस्य द्विदिवसीया यात्रा समापिता। स्वीडन देशस्य प्रवासे अनेकानि महत्वपूर्णानि परिणामानि प्राप्तानि। येन द्वैपाक्षिक सम्बन्धेषु नूतना गतिः प्राप्ता इति श्रीमोदिना सामाजिक अन्तर्जालीय पटले उक्तम्। सः अवदत् यत् तेषां द्वैपाक्षिक उपबन्धान् व्यूहात्मक सहभागित्वं प्रति उन्नतीकरणात् आरभ्य संयुक्त नवान्वेषण सहभागित्वम् इत्यस्य द्वितीयो भागः अथ भारत स्वीडन प्रौद्योगिकी कृत्रिम बुद्धिमत्ता मार्गस्य आरम्भात् आरभ्य आगामिषु 5 वर्षेषु द्वैपाक्षिक व्यापारं द्विगुणीकरणस्य लक्ष्यम् अभवत् इति। सः स्वीडन देशस्य जनेभ्यः स्वीडन देशस्य सर्वकाराय प्रधानमन्त्री उल्फ क्रिस्टरसन इत्यस्मै च स्नेहाभिवर्षणाय धन्यवादाभावान् प्रायच्छत्। अग्रिमेषु 5 वर्षेषु द्वैपाक्षिक आर्थिक विनिमयं द्विगुणीकर्तुं मेक इन इंडिया मेड विथ स्वीडन इत्येतयोश्च उपक्रमयोः विशेषतः हरित हाइड्रोजन सेमीकंडक्टर्स उन्नत विनिर्माणम् इत्यादिषु क्षेत्रेषु सहकारं सुदृढीकर्तुं समग्र मार्गचित्रस्य लक्ष्यम् अस्ति इति सः प्रावोचत्। कांग्रेस नेता वीडी सतीशनः ह्यः प्रातः तिरुवनन्तपुरम नगरस्य केन्द्रीय क्रीडाङ्गणे आयोजिते भव्य समारोहे केरलम् इत्यस्य नूतन मुख्यमन्त्री रूपेण शपथवचनं स्वीकृतवान्। राज्यपालः राजेन्द्र विश्वनाथ आर्लेकरः श्री सतीशनं पदस्य गोपनीयतायाः च शपथं कारितवान्। मुख्यमन्त्रिणा सह 21 सदस्याः मन्त्रिपरिषदः कार्यभारं स्वीकृतवन्तः। अस्मिन् कार्यक्रमे कांग्रेस पक्षस्य अध्यक्षः आसीत्। पश्चिमबंग प्रदेश सर्वकारेण स्वस्य निर्वाचनस्य प्रतिज्ञानात् अनुसारं कथितं संस्थागत भ्रष्टाचारस्य महिला विरुद्धम् अत्याचारस्य च अन्वेषणार्थं 2 अन्वेषण आयोगौ निर्मितौ। मुख्यमन्त्री सुवेन्दु अधिकारी ह्यः राज्यमन्त्रिमण्डलस्य अनुमोदनानन्तरम् अस्य निर्णयस्य घोषणा कृतवान्। केन्द्रीय गृह सहकारिता च मंत्री अमित शाह ह्यः रायपुरे राज्यस्तरीय कार्यक्रमे अत्याधुनिक डायल 112 इति आपत्कालीन प्रतिक्रिया वाहनानाम् आधुनिक फॉरेन्सिक मोबाइल यानानां च ध्वज प्रदर्शनपूर्वकं शुभारम्भं कृतवान्। सर्वकारः अवदत् यत् देशे तैलेन्दन शोधागाराणि सामान्यरूपेण कार्यं कुर्वन्ति। भारते च वर्तमानिक पश्चिमेष्या संकटेन आयात बाधायाः अनन्तरम् अपि पर्याप्तानि अशोधितै धनभण्डाराणि सन्ति इति। पश्चिम बंग सर्वकारस्य मंत्रिपरिषद विभिन्नेभ्यः सर्वकारीय सेवारतेभ्यः अन्येभ्यः राज्य अनुदान प्राप्त संस्थानां विद्यालयानां च कर्मचारिभ्यश्च सप्तम वेतन आयोगस्य निर्माणाय सिद्धान्ततः अनुमोदनं दत्तवान्। उत्तर प्रदेशे ह्यः योगी आदित्यनाथ इत्यस्य मंत्रिमण्डलेन ओबीसी आयोगस्य संविधानम् अनुमोदितम्। आयुष मंत्रालयः ह्यः वर्तमान ग्रीष्मकालाय अत्याधिक उष्णतया सह उष्णतरङ्गस्य च विषये विस्तृतं सार्वजनिक स्वास्थ्य परामर्शं प्रकाशयत्। परामर्शत्वेन मन्त्रालयेन उक्तं यत् पर्याप्ततया जलग्रहणं व्यस्ततायामपि सूर्यप्रकाशः प्रत्यक्षः संसर्गात् निवारणं विद्युत्श्लेषैः समृद्धानां ऋतुकालिक फलानां द्रवाणां च सेवनं करणीयम् इति प्रकटयत्। सामाजिक अन्तर्जालीय पटले मन्त्री अवदत् यत् द्वैपाक्षिक सम्बन्धानां व्याप्तिम् अधिकं विस्तारयितुम् उभयोः देशयोः भ्रमणार्थम् उत्सुकः अस्ति इति वार्ताः। धन्यवादाः।